ॐ ऐं क्रीं श्रीं ऐं क्लौं ऐं नमो भगवते वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्दिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्वाक्षिचक्षुर्मुहदीचिक्मां स्तम्भनां कुरु कुरु शीघ्रं वश्यम् ऐं क्लौं टः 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 अस्त्राय पड ॐ ऐं क्रीं श्रीं ऐं क्लौं ऐं नमो भगवते वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्दिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्वाक्षिचक्षुर्मुहदीचिक्मां स्तम्भनां कुरु कुरु शीघ्रं वश्यम् ऐं क्लौं टः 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 अस्त्राय पड ॐ ऐं क्रीं श्रीं ऐं क्लौं ऐं नमो भगवते वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्दिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्वाक्षिचक्षुर्मुहदीचिक्मां स्तम्भनां कुरु कुरु शीघ्रं वश्यम् ऐं क्लौं टः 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 अस्त्राय पड ॐ ऐं क्रीं श्रीं ऐं क्लौं ऐं नमो भगवते वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्दिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्वाक्षिचक्षुर्मुहदीचिक्मां स्तम्भनां कुरु कुरु शीघ्रं वश्यम् ऐं क्लौं टः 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 अस्त्राय पड ॐ ऐं क्रीं श्रीं ऐं क्लौं ऐं नमो भगवते वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्दिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्वाक्षिचक्षुर्मुहदीचिक्मां स्तम्भनां कुरु कुरु शीघ्रं वश्यम् ऐं क्लौं टः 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 अस्त्राय पड ॐ ऐं क्रीं श्रीं ऐं क्लौं ऐं नमो भगवते वातालि वातालि
वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्दिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्वाक्षिचक्षुर्मुहदीचित्वां स्तम्भनां कुरु कुरु शीघ्रं वश्यम् ऐं क्लौं टः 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 अस्त्राय पड ॐ ऐं क्रीं श्रीं ऐं क्लौं ऐं नमो भगवते वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्दिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्वाक्षिचक्षुर्मुहदीचित्वां स्तम्भनां कुरु कुरु शीघ्रं वश्यम् ऐं क्लौं टः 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 अस्त्राय पड ॐ ऐं क्रीं श्रीं ऐं क्लौं ऐं नमो भगवते वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्दिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्वाक्षिचक्षुर्मुहदीचित्वां स्तम्भनां कुरु कुरु शीघ्रं वश्यम् ऐं क्लौं टः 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 अस्त्राय पड ॐ ऐं क्रीं श्रीं ऐं क्लौं ऐं नमो भगवते वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्दिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्वाक्षिचक्षुर्मुहदीचित्वां स्तम्भनां कुरु कुरु शीघ्रं वश्यम् ऐं क्लौं टः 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 अस्त्राय पड ॐ ऐं क्रीं श्रीं ऐं क्लौं ऐं नमो भगवते वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्दिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्वाक्षिचक्षुर्मुहदीचित्वां स्तम्भनां कुरु कुरु शीघ्रं वश्यम् ऐं क्लौं टः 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 अस्त्राय पड ॐ ऐं क्रीं श्रीं ऐं क्लौं ऐं नमो भगवते वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्दिनि नमः रुन्दे रुन्दिनि नमः
जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्वाक्षिचक्षुर्मुहदीचिक्मां स्तम्भनां कुरु कुरु शीघ्रं वश्यम् ऐं क्लौं टः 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 अस्त्राय पड ॐ ऐं क्रीं श्रीं ऐं क्लौं ऐं नमो भगवते वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्दिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्वाक्षिचक्षुर्मुहदीचिक्मां स्तम्भनां कुरु कुरु शीघ्रं वश्यम् ऐं क्लौं टः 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 अस्त्राय पड ॐ ऐं क्रीं श्रीं ऐं क्लौं ऐं नमो भगवते वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्दिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्वाक्षिचक्षुर्मुहदीचिक्मां स्तम्भनां कुरु कुरु शीघ्रं वश्यम् ऐं क्लौं टः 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 अस्त्राय पड ॐ ऐं क्रीं श्रीं ऐं क्लौं ऐं नमो भगवते वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्दिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्वाक्षिचक्षुर्मुहदीचिक्मां स्तम्भनां कुरु कुरु शीघ्रं वश्यम् ऐं क्लौं टः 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 अस्त्राय पड ॐ ऐं क्रीं श्रीं ऐं क्लौं ऐं नमो भगवते वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्दिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्वाक्षिचक्षुर्मुहदीचिक्मां स्तम्भनां कुरु कुरु शीघ्रं वश्यम् ऐं क्लौं टः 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 अस्त्राय पड ॐ ऐं क्रीं श्रीं ऐं क्लौं ऐं नमो भगवते वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्दिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां
सर्वाक्षिचक्षुर्मुहदीचिक्मां स्तम्भनां कुरु कुरु शीघ्रं वश्यम् ऐं क्लौं टः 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 अस्त्राय पड ॐ ऐं क्रीं श्रीं ऐं क्लौं ऐं नमो भगवते वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्दिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्वाक्षिचक्षुर्मुहदीचिक्मां स्तम्भनां कुरु कुरु शीघ्रं वश्यम् ऐं क्लौं टः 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 अस्त्राय पड ॐ ऐं क्रीं श्रीं ऐं क्लौं ऐं नमो भगवते वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्दिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्वाक्षिचक्षुर्मुहदीचिक्मां स्तम्भनां कुरु कुरु शीघ्रं वश्यम् ऐं क्लौं टः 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 अस्त्राय पड ॐ ऐं क्रीं श्रीं ऐं क्लौं ऐं नमो भगवते वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्दिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्वाक्षिचक्षुर्मुहदीचिक्मां स्तम्भनां कुरु कुरु शीघ्रं वश्यम् ऐं क्लौं टः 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 अस्त्राय पड ॐ ऐं क्रीं श्रीं ऐं क्लौं ऐं नमो भगवते वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्दिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्वाक्षिचक्षुर्मुहदीचिक्मां स्तम्भनां कुरु कुरु शीघ्रं वश्यम् ऐं क्लौं टः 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 अस्त्राय पड ॐ ऐं क्रीं श्रीं ऐं क्लौं ऐं नमो भगवते वातालि वातालि वाराहि वाराहि वराहमुखि वराहमुखि अन्धे अन्दिनि नमः रुन्दे रुन्दिनि नमः जम्बे जम्बिनि नमः मोहे मोहिनि नमः स्तम्भे स्तम्भिनि नमः सर्वदुष्टप्रदुष्टानां सर्वेषां सर्वाक्षिचक्षुर्मुहदीचिक्मां स्तम्भनां कुरु कुरु शीघ्रं वश्यम् ऐं क्लौं टः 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 टः
अस्त्राय पड